वदन्तु पादकुक्षवक्षो देशां भास्कुत्रपरदाकृतशशिकलाम् इन्दुकुन्दावदातामक्षस्रकुम्भचिन्ताधिकितपरकरां प्रदीक्षणां च समस्थामच्छाकल्पामच्छगनपरां भारतीं तां नमामि। नमामि। एतावता पञ्चमसूत्रपर्यन्तम् अस्माभिः महायन्त्रे दशारद्वयं रविबिम्बत्वं दशारयुग्मस्य रविबिम्बत्वं कथं साध्यते इति लक्ष्मीचक्रत्वं विभाव्यते इत्यस्य विवरणम् आसीत्। जी प्रकृति मायेय त्रिविधं मण्डं भवति। प्राकृतण्डं मायेयं मण्डं इदानीं प्रकृत्यण्डम् आरभ्यते। जी देहात्मनोरित्यादि देहात्मनोर्देहात्मपर्याययोः प्रकृतिपुरुषोर्मध्ये अत्र विसर्गप्रकरणे देहः प्रमाता तस्य देहस्य निलयोऽपि आश्रयोऽपि अभिशब्देन अङ्गित्वसम्भावना प्रतीयते। देहस्य विमर्शपरिणामस्य आत्मनः प्रकाशं विना कुत्रापि देहात्मनो देहोऽत्र तस्य निलयोऽपि तदङ्गमात्मा देहोऽत्र तस्य निलयोऽपि तदङ्गमात्मा आत्मा यथा भवति मातृपदं वपुश्चेत् आत्मा यथा भवति मातृपदं वपुश्चेत् तल्लीनमस्त्यविरगः शिवयोः स्वभावः इति षष्ठः नमस्त्यविरहः शिवयोः स्वभावः जाड्यादहङ्कृतिरिति प्रथते विमर्शो जाड्यादहङ्कृतिः विमर्शो बुद्धिर्जडा जडतया मनसस्त्वजाड्यात् बुद्धिर्जडा जडतया मनस्त्वजाड्यात् त्रैगुण्यमेतदबहिः करणत्रयं स्यात् त्रैगुण्यमेतदबहिः स्यात् सौषुप्तजाग्रदवशेषदशा निदानम् सौषुप्तजाग्रदवशेषदशा जाड्याद् अहङ्कृतिरिव प्रथते विमर्शो विमर्शः विमर्शप्रथा एव अहङ्कृतिरिव यतोहि जाड्यस्पर्शात् अहङ्कृतिः यथा अहङ्कृतिः भवति अहमहम् इति अनुभवः भवति विमर्शः अपि तादृशः भवति। बुद्धिर्जडा जडतया मनसस्त्वजाड्यात् इदानीम् अहङ्कार बुद्धि मन इति कर्णत्रयेषु एतेषां प्रकाशविमर्शयोर्व्याप्तिः कथं भवति? बुद्धिर्जडा जडतया बुद्धिः जडापि अजडापि मनसस्त्वजाड्यात् मनः अजडः मनसस्त्वजाड्यात् त्रैगुण्यमेतदवहिः करणत्रयं स्यात् अवहिः अभ्यन्तरे करणत्रयं मनबुद्धि अहङ्कारः एतेषां त्रिगुणात्मकत्वम् इति आगमेषु प्रसिद्धम्। सौषुप्तजाग्रदवशेषदशा निदानम् करणत्रयं यथा सत्वात् जागरणं विद्धि रजसा स्वप्नमादिशेत् कश्चित् श्लोकः वर्तते एकैकस्य सत्वरजतम इति एतेषां रचयेन जागृतसुषुप्त्यादि अवस्थाः भवन्ति।
सौषुप्त त्रैगुण्यमेतदवहि करणत्रयं स्यात्। विमर्शस्य अहंकारस्य जाड्यात् तमोगुणः, मनसः सतोगुणः, रजोगुणः वा बुद्धिः सतोगुणः। ये पशुदशायाम् एवं भवति। प्रतिविज्ञा विमर्शिनी प्रतिविज्ञा हृदयकारेण तत्र श्लोकः उदाहरणमस्ति यत् अपशोः एतानि ज्ञानेच्छा क्रिया इत्यादि शक्तयः भवन्ति शिवस्य। जी पशोः भवन्ति त्रिगुणात्मिका प्रकृतिः। तत्त्रिगुणात्मिकाकृत्याः संयोगेन मनबुद्धि अहंकाराः सन्ति और एतेषां गुणत्रयस्य संयोगेन अभ्यन्तरे अवहिः करणत्रयं स्यात्। सौषुप्तिजाग्रदवशेषदशा निदानम्। सुषुप्तिदशायाः जागृतदशायाः अवशेष स्वप्नदशायाः निदानं त्रिगुणात्मिका प्रकृतिः सहजकारात्मिका इति एतावता सप्तमे मंत्रे जी प्रतिपादितम्। तस्य व्याख्यां पठ्यताम्। जी एवं धर्मिणोः देहात्मनः स्वरूपं विचार्य इदानीम् अहंकार बुद्धि मनोरूपेण त्रिविधस्य विमर्शादभिन्नस्य धर्मस्य स्वरूपं परामर्शति। जाड्य इत्यादि विमर्शजाड्यात् जडत्वभूमिका परिग्रहात् अहंकृतिः इति प्रसिद्धो भवति। जडत्वभूमिका परिग्रह विमर्श एव अहंकार शब्देन व्यवह्रियते। विमर्शे जाड्यं कथं भवति इति यत्र तन्त्रालोककारेण लिखितं, यत्र विमर्श एव अविद्या अज्ञानस्य संयोगेन विमर्शः सांद्रतां आपन्नः विकल्पाद्याकारेण स्फुरति। विकल्प एव तत्र जाड्यं। विमर्शे जाड्यं क्वचित् विरुद्धमेव प्रतीयते, तस्य एवं समाधानं क्रियते। जी देहे अहमिति यः अयं विमर्शः स एव जडः विमर्शः अहंकारः। जडभूत देहाश्रतत्वेन तत्कर्मत्वात्। अयमेव जडविमर्शः अन्तःकक्ष्यायाम् अहंकारः सन् देहधर्म बहिःकक्ष्यायां शवदादिपञ्चकरूपः सन् भूतचतुष्टयाङ्कायाः पृथिव्याः अङ्गिन्याः धर्मः। अथ विमर्श एव जडाजडत्वभूमिका परिग्रहे बुद्धिः इति व्यवह्रियते इत्याह। बुद्धिर्जडाजडतया इति क्रियासाधनम् इन्द्रियं स्वयमपि स्थौल्येन क्रियारूपत्वात् जडञ्च स्वत एव स्पन्दमानत्वात् अजडञ्च। अतः क्रियासाधनरूपेण जडाजडो विमर्शः अन्तःकक्ष्यायां बुद्धिः इत्युच्यते। बहिःकक्ष्यायां वागादिपञ्चकम् उच्यते। अथ विमर्श एव अजडत्वभूमिका परिग्रहेण मन इत्युच्यते। विमर्शस्य अजडत्वं ज्ञानसाधनरूपेण। ज्ञानसाधनं खलु मनः मनश्चक्षुरादिकम् अन्तर्बहिःकक्षा विभक्तं सूक्ष्मरूपतया बुद्धि वागादि विलक्षणं पदं जडमेव। एवं विमर्शरूपम् अहंकारादन्तःकरणत्रयमेव गुणत्रयम् इत्याह त्रैगुण्यम्। एतद् बहिःकरणत्रयम् अन्तःकरण त्रय वैगुण्यं सत्वादि त्रिगुणसमाहारः स्यात्। अहंकारः रजोगुणः उत्पत्तिरूपत्वात्, बुद्धिः सत्वं स्थितिरूपत्वात्, मनसः तमोगुणः संहाररूपत्वात्। चिदेकाकारता खलु संहारः प्रकाशविश्रान्तिरूपः लौकिकैः तम इत्युच्यते। अच्छा प्रकाशस्यापि विश्रान्तिर्भवति विचरणः चिदेकाकारतायाः। प्रकाशस्यापि विश्रान्तिः भवति, प्रकाशः स्वयं विश्रान्तिः अपि भवति। उभयथा तत् क्रमभेदेन
अग्रिमे ज्ञापयिष्यति। अवस्थात्रयेषु कतः भ्रमणं कथं भवति, स्वप्ने जागृति वा य एष पुरुषो माया परिभ्रमः इत्यस्य प्रसङ्गः अग्रिमे मन्त्रे आयाति। चिदेकाकारता खलु संहारः प्रकाशविश्रान्तिरूपः लौकिकैः तम इत्युच्यते। नीर् तदस्य मनसः लौकिकापेक्षया एव तमस्त्वम्। अथवा क्रियायाः संहारपक्षे क्रियारूपो अहङ्कारः तमः, ज्ञानरूपं मनः रजः, अजडत्वं जगद् उत्पत्तिदशा जडत्वं संहारः इति लौकिकपक्षः। लौकिकः पक्षः। अत्र जडत्वाजडत्वे अपि एवं ऊहनीयं भवति। लौकिकः पक्षः, अलौकिकः पक्षः। जडत्वं जगदुत्पत्तिदशा, ये योग सिद्धान्ते विपरीतं भवति। लोकरूढ्या ज्ञानं ज्ञानरूपं मनोरजः अजडत्वं जगद् उत्पत्तिदशा, यतोहि चैतन्यात् एव सर्वं जगद् उत्पद्यते। जडत्वं तत्संहारः, तस्य संहारादिभिः स्वकारेण प्रलीयन्ते अव्याकृतादौ लौकिकानां पक्षः। योगसिद्धान्ते जडत्वं जगदुत्पत्तिदशा। यदा बहिर्मुखतयाः ससृक्षोन्मेषेण स्वप्रकाशात्मः परशिवः संसरति तदानीं तस्य जडत्वम्। यदानीं संसारं संहृत्य स्वमहिमनि अवतिष्ठते तदानीं संहारदशा च अजडत्वं चैतन्यम् इति योगसिद्धान्तः। स्पष्टं? अतो यथा विवक्षितं जडाजडयोः अहङ्कारमनसोः तमो रजो गुणयोः योजना कर्तव्या। अथ एतत् देहान्तःकरणत्रयं सुप्त्यादिदशा त्रयबीजं सुषुप्त्यात् दशा इत्याह। सुषुप्तिरेव सुषुप्तं, सुषुप्तिजाग्रद्भ्याम् अवशेषदशा स्वप्नः, अहङ्कारः जडत्वात् सुषुप्तिनिदानं, बुद्धिः जडाजडतया जागृन्निदानं, मनस्तु अजडतया स्वप्ननिदानम् इति विवेकः। निदानम् इति पदं स्पष्टम्? आश्रयम् इति संशयः। निदानं न प्रतीकं। प्रतीकं यथा भगवतः सुदर्शनम् अग्नितत्त्वस्य निदानं, कौमुदकी पृथ्वी तत्त्वस्य निदानम्। अच्छा, एक निदानशास्त्रं भवति। प्रतीकम् इति यावत्तु लोकभाषायां प्रतीकम् इति सुबोधगम्यः। इदानीं देहिनो गुणत्रयमय प्रकृतियोगेन सुप्त्यादिदशात्रये परिभ्रमणम् इत्याह। देहीति तास्वप्यहङ्कृतिपुरःसरणात् त्रिपुट्यां देही गुणत्रयमय दशासु देही गुणत्रयमय प्रकृतिर्दशासु सुप्त्यादिकासु नियमात् परिबम्भ्रमीति। सुप्त्यादिकासु नियमात् परिबम्भ्रमीति। तास्वप्यहङ्कृतिपुरः शरणात् त्रिपुट्यां तास्वप्यहङ्कृतिपुरः शरणात् त्रिपुट्यां मेयोन्नतिं कलयति प्रमुखक्रियांशम्। मेयोन्नतिं कलयति प्रमुखः क्रियांशम्। मेयादिका सततयुक्त्रिपुटी मनस्ताम्। मेयादिका सततयुक् मेयादिका सततयुक् त्रिपुटी मनस्ताम्। सततयुक् त्रिपुटी मनस्ताम्। मेयादिभासयति मूढमहं क्रियात्मा। मेयादिभासयति मूढमहं क्रियात्मा। मात्रादिभासयति चाथ निजस्वभावात्। मात्रादिभासयति चाथ निजस्वभावात्। बुद्धिश्च मध्यमपदे मन एव बोध्यम्। बुद्धिश्च मध्यमपदे मन एव बोध्यम्।
देही गुणत्रयमय प्रकृतिर्दशासु सुप्त्यादिकासु नियमात् एवं भ्रमीति। देही देहः अस्य अस्ति इति देही जी सदेही गुणत्रयमय प्रकृतिर्दशासु प्रकृतेः यदानीं गुणत्रयमयः संसरणं भवति मायातः किं करोति सुप्त्यादिकासु तत्तत् गुणानुरोधेन जागृत स्वप्न सुषुप्ति आदिदशासु नियमात् परिबम्भ्रमीति। नियमात् नियमनं भवति। नियमात् अर्थात् एका एव दशा सदैव न भवति। यतो हि नियतः त्रिगुणात्मकया प्रकृत्या नियतः तथैव मायाशक्ति किं भवति स्वप्ने जागृति बाह्येषु पुरुषो माया परिभ्रान्तः। मायया त्रिषु दशासु नियतः नाम यथा यदि किं नियतः नाम बद्ध इव प्रकृत्या प्रेरितः त्रिषु अपि दशासु बम्भ्रमीति। तास्वपि अहङ्कृति पुरस्सरणाः त्रिपुट्यां तत्रापि अहङ्कृति पुरस्सरं त्रिपुटी मात्रमानमेय इति त्रिपुट्यां मेयोन्नतिं कलयति प्रमुखक्रियांशम्। तत्र ज्ञानेच्छा क्रिया इति अस्य मते ज्ञानेच्छा क्रिया अर्थात् शिवस्य जागृतावस्थायां पशोः गुणत्रयात्मकसंसरणेऽपि अनुगतिः भवति इति अनेन सप्तमेन सूच्यते। जी अष्टमेन अष्टमेन नवमेन तत्र ज्ञानेच्छा क्रिया इति त्रिपुटीनां यत् अपशोः शिवस्य क्रियाशक्तयः सन्ति तापि प्रमुखान् क्रियांशेन प्रमुखेन तत्र मेयस्य उन्नतिं कलयति मेयस्य अतिरेकः भवति। मेयादिका सततयुक् त्रिपुटी मनस्तां मेयादिभिः त्रिपुट्याः सततं युक्तः मनः तां मेयादीं त्रिपुटीं भासयति। मूढमहं क्रियात्मा मात्रादिभासेति चाथ निजस्वः बुद्धिश्च मध्यमपदे मन एव बोध्यम। बुद्धि अपि उभयोः मन और अहंकार इत्यनयोः अंतर्गते बुद्धि मध्यमपदे मन एव भवति। कथं मात्रादिभासे इति च निजस्वभावात् मात्रा शब्दस्पर्शरूपरस गन्धादीनां भासकत्वात् बुद्धिपदे बुद्धिरेव मन इति मन एव भवति। पठ्यतां टीकां पठ्यते। मेयादीति पूर्वम् अष्टमम् इदानीम् अष्टममपि पठनीयं वा? अष्टमम् अपि देहि इति देहि देहाभिमानी प्रमाता गुणत्रयमय प्रकृतिः गुणत्रय संसृष्टिरूपिणी प्रकृतिः स्वभावः देहपर्यायः यस्य तयोक्तः तथोक्तः। एतेन गुणत्रय संसृष्टिरेव प्रकृतिः इति प्रकृतिलक्षणम् उक्तम्। एवं रूप प्रकृतिः जीवः सुप्त्यादिकासु दशासु सुषुप्ति जागृत् स्वप्नेषु नियमात् अभिविचारेण परिपम्भ्रमीति पुनः पुनः भवति। तास्वपि दशासु अहङ्कृति पुरस्सरणात् एकधर्मस्य अहङ्कारस्य प्राधान्यात् त्रिपुट्यां प्रमातृ प्रमाण प्रमेय रूपायां संसार कलाप संपुटिकायां नेयोन्नतिं प्रमेय व्याप्तिं प्रमुख क्रियांशं प्रधान क्रियांशः यस्य अस्मिन् कर्मणि तथा कलयति विमृशति। देहस्य प्रमातृत्वे तद्धर्मस्य विमर्शस्य जडत्वात् जड पक्षस्य प्रमेयस्य व्याप्त्यनुसन्धानं भवति। विमर्शस्य जडत्वात् प्रमेयः जडपक्षः जड़ इत्यनेन संसरणं भवति। अजड़ इत्यस्य
स्वभाव विश्रांति स्वभाव औन्मुख्यम तद्व्याप्त्यनुसंधानं भवति इत्यर्थः। इदानीं सर्वस्यान्तःकरणरूपमन एव प्रमाणभूतं मनस एव अहङ्कारादयो भूमिकाः मनसो विमर्शपथरूपत्वात् विमर्शे वैभवं मनोवैभवम् इति व्युत्पादे। इदानीं मनसः एव एवं संगति लगति मनो हि सर्वभूतानां कारणं बन्धमोक्षयोः इति मनसः प्राधान्येन अन्येषां बुद्धिकारादीनाम् ऊहा भवति इति मनोवैभवं व्युत्पादयति। जी श्लोक मेयादिका मेयमानमात्ररूपा त्रिपुटी त्रयाणां मेयादिपुटानां समाहारः त्रिपुटी सततयुक् अन्योन्य अविनाभावस्वभावा तां त्रिपुटीं मनः विमर्शस्य मूलरूपं मूढं जाड्यपर्याय मौढ्य भूमिका परिग्रहेण अहंक्रियात्म अहंकार स्वरूपं सत् मेयादि भासयति प्रमेयादिकं यथा तथा भासयति ज्ञेय व्याप्तिं दर्शयति इत्यर्थः। मनसे एव अनुसंधानम् अहंकारे आरोप्यते इत्यर्थः। अथ तदेव मनः निजस्वभावात् अजडरूपात् अजडरूपं निजस्वभावं परिगृह्य इत्यर्थः। तां त्रिपुटीम् इति अनुवर्तते। मात्रादि भासयति प्रमात्रादिकं यथा तथा भासयति चित् प्रमात्र व्याप्तिं दर्शयति इत्यर्थः। मन एव मध्यमपदे जड अजड समानपदे जडाजड पद परिग्रहेण इत्यर्थः। बुद्धिश्च प्रमेय प्रमात्रोः समव्याप्ति प्रदर्शिका बुद्धिश्च मन एव इति बोध्यम्। उक्तम् अयं कारणीकृत्य पवर्गे प्रकृत्यादितत्त्वसन्निवेशं दृढीकृत्य उपदर्शयति। इदानीम् एतेषां जागृतावस्थासम्बन्धी स्पर्शेषु पवर्गस्य तस्मात् पकारवपुषः प्रकृतेः प्रमातुः आत्मा मकारवपुरन्तर एव लीनः। प्रकृतेः पकारवपुषः प्रमातुः आत्मा मकारवपुषान्तरे एव लीनः। ये अपवर्गस्य एवम् अत्र संगतिः क्रियते। अदेनं श्वः अध्यक्ष जी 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 सर किं तत्र ज्वरः अपि अस्ति? किञ्चित् ज्वरः 99 आसीत्। विश्रान्तिं स्वीक्रियताम्। एवम् औषधं स्वीक्रियते? न तावत् सामान्यं मधुमेह औषधिः तावत् सेव्यते। ओम स्तमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरुचुषां कथं वमालां बिभ्राणामापादतललम्बिनी तस्मिन् सम्पूर्णे नारायण तस्मात् परैव जननी समुपासनीया इत्यस्य सारांशमस्ति। जी